दिव्यधूपमाग्रापयामि भुवनाधिपतिश्च त्वमिडा देवर्मननीयम् अमृतात्वा यो अग्नाप्स्यवोषधि स्वा तस्मै नमसा विधेमते एते सहस्रगं पाश्यं भृत्यान् तवे तानग्नस्य माय्यां सर्वामेजामये मृत्यवे स्वाहा सहस्रयोजने वदन्मानि तन्मसि अस्मिन्महन्तर्णवे अन्तरिक्षे भवादि तेषागुं सहस्रयोजने पदन्मानि तन्मसि ये पदं पतिरक्षय ऐलाभृता योधाः ये तीर्थानि सृकावन्त काम च मे स्तोम च मे यजुश्च मे दीक्षा च मे त्रिपुश्च श्यामं च लोहं च अग्निश्च आपश्च विहृदयश्च मे ओषधयश्च मे कृष्णपश्च मे ग्राम्याश्च मे बसवरण्याश्च यज्ञेन कल्पतं वित्तं च वित्तिश्च मे भूतं च भूतिश्च मे वसु च मे कर्म च मे शक्तिश्च मार्तश्च येमश्च इतिश्च मे गतिश्च मे ओं गर्भाच्च मे वस्या च मे त्रवी च मे दित्यवा च मे दित्यवी च मे लोक्याय च पुष्पन्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमो आसुसेनाय च सुरताय च नमः सूराय च भुविन्दते च नमः वर्मिणे च वरुतिने च नमः बिल्विने च कवचिने च नमः सुताय च सुतसेनाय च हरः ओं नमो दुन्दुभ्याय च अनन्याय च नमः दुष्टवेशा प्रमुसाय च नमः दूताय च प्रहिताय च नमः विसङ्गिने च विशिलिमते च नमः स्थिष्णे च रेचायिने च नमः वायुदाय च सुगन्धने च नमः शित्याय च पत्याय च नमः वस्याय च वर्ष्याय च नमः मेघ्याय च विद्युत्याय च नमः इन्द्रियाय च तप्याय च नमः वात्याय च रेश्म्याय च नमः वास्तव्याय च वास्तुपाय च हरः ओं नमः सोमाय च रुद्राय च नमः ताम्राय च रुणाय च नमः सिंहाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वदाय च दूरे वदाय च नमः अन्त्रे च हीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च नानापक्षमन्वितं दधिक्षीरकृतोपीतं नैवेद्यं प्रतिगृह्यत गङ्गादेवताभ्यो नैवेद्यं निवेदयामि नैवेद्यानन्ते आचमनीयं समर्पयामि पूगे फलं ताम्बूलं समर्पयामि मध्ये मध्ये स्वादोदकं समर्पयामि ओं तदेव लग्नं सुदिनं तदेव ताराबलं केन्द्रबलं तदेव विद्याबलं दैवबलं तदेव गौरीपदे तेन्द्रगं स्मरामि सुमुहूर्ते सावधान सुलग्ने सावधान श्री पार्वती परमेश्वर ध्यान सावधान ओं ऋग्वेदाय स्वाहा ओं यजुर्वेदाय स्वाहा ओं सामवेदाय स्वाहा ओं अथर्ववेदाय इदं नमः पूरक कुंभकलेशक प्राणानायम्यम् अपपुष्पस्यम् कुसुमाक्षलां गृहीत्वा ओं गुरुदेवो महादेवो गुरुदेवो सदाशिवं गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः गुरुवे सर्वलोकानां विषजे भवरोगिणा निधये सर्वविद्यानां दक्षिणामूर्तये नमः यशिवो नाम रूपाभ्यं या देवी सर्वमङ्गलातयस्मं सम्पाणार्थं च जयतो जयमङ्गलं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते त्रैलोक्यसम्पदालैक्य समुल्लेखनवित्तये
सच्चिदानन्दरूपाय शिवाय ब्रह्मणे नमः। यामाहु सर्वलोकानां प्रकृतिं शास्त्रपारगां तां धर्मचारिणीं शम्भो प्रणमामि परं शिवं पञ्चाननतनो शान्ति सर्वशान्तिरस्तु अभिषेकमस्तु सर्वे जनाः सुखिनो भवन्तु। सौराष्ट्रे सोमनाथश्रीशैल्य मल्लिकार्जुनम् उज्जयिलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि देवमुनिप्रवराचितलिङ्गं कामदहनकरुणाकरलिङ्गं रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं शुद्धसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं शुद्धसुरासुरवन्द्यकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं तत्सुयज्ञविनाशकलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणावनसेवितलिङ्गं भावै भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदाचितलिङ्गं परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं मुरारिसुरार्चितलिङ्गं निर्मलभाषितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिङ्गसंहारम् एकदिवं शिवार्पणम् विशाखैर्विवर्वैश्च अचिकैः कोमलैः शुभैः तव पूजां ग्रहीष्यामि एकदिवं शिवार्पणम् ओम शिवाय नमः ओम गंगांगिने नमः ओम विष्णुवल्लभाय नमः ओम चित्ताय नमः ओम विनाथाय नमः ओम चित्ताय नमः ओम वत्सलाय नमः ओम बलाय नमः ओम शिवाय नमः ओम लोकेशाय नमः ओम शिवाय नमः ओम शिवप्रियाय नमः ओम शिवाय नमः ओम नमामिने नमः ओम नामालये नमः ओम नकासुरसूदनाय नमः ओम गंगाधराय नमः ओम गणाकाक्षाय नमः ओम कालकालाय नमः ओम सरस्वताय नमः ओम गणपाणिये नमः ओम गंगाधराय नमः ओम कैलासवासिने नमः ओम रजनीय नमः ओम गौराय नमः ओम शंकाय नमः ओम समरूढ़ाय नमः ओम रूढ़ितविग्रहाय नमः ओम प्रियाय नमः ओम समयाय नमः ओम जनस्पराय नमः ओम सर्वज्ञाय नमः ओम मूर्तये नमः सदा वसन्ते हृदयारविन्दे तत्सर्ववरेण्यं भर्गो देवस्य धीमहि यो न प्रचोदयात् तन्नो प्रचोदयात्
अमृतोपस्तरमसि सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्मयः त्वं चिन्मयः त्वमानन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं